श्रीगुरुभ्यो नमः हरिः ओं सुखं वरदं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनसंवन्नोदयस्य दशादवन्दनो देवी सरस्वती वाजेश्वरवाजनेपदे श्रीनामो श्रीमहागणाधिपतये नमः महासरस्वत्यै नमः आदित्याय च सोमाय मङ्गलाय बुधाय च पुरुषप्रतिदेशस्य राहवे केतवे नमः आदित्यादिनवानां ग्रहाणां देवताभ्यो नमः हरिः ओम् आदित्यवानां ग्रहाणां देवताभ्यो देवदेवताभ्यो नमः नमस्कारः समर्पयामि आगमनार्थं देवानां गमनार्थं आगमवाहयामि अपवित्रपवित्रवा सर्वा विष्टाङ्गदेवा यस्मरेस्मरेकाक्षं तपायाध्यं तद्वदे पुण्ड्रेकाक्षं पुण्ड्रेकाक्षाय नमः नेत्राभिन्यः आभिन्यां केतवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः विष्णवे नमः मत्स्योदनाय नमः त्रिविक्रमाय नमः वामनाय नमः शेखराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः दामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अमृताय नमः पुरुषोत्तमाय नमः लोचनाय नमः नारसिंहाय नमः जनार्दनाय नमः वेन्द्राय नमः हरये नमः श्रीकृष्णाय नमः श्रीकृष्णब्रह्मणे नमः उत्तिष्ठन्तो ब्रह्मकर्म समारभे एतं भोः वं भवः वं सुमः वं महः वं जनः वं तपः वं सत्यं वं प्रसुरे ऐं वर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओमा पूज्यो देवतं ब्रह्मभोगपुरं भगवद्गीता भगवद्गीतायां सुधे श्रवणे मुहूर्ते श्रीमहाविष्णुः वर्तमानस्य ब्रह्मणः देवराजे सर्वराजे वैवस्वतन्त्रे कलियुगे भौतिके भद्रवर्षे भद्रखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्य वायुदिग्भागे महानद्य मध्यदेशे भागवसन्निधौ श्री देवी पोचमदेवता पादसन्निधौ विडियोस्तन्द देवी पोचमदेवता पादसन्निधौ भगवत्सन्निधौ वस्तुवर्तमानविहारिः चान्द्रमानेन श्री दक्षिणायने वर्षऋतुः श्रावणमासे कृष्णपक्षे सप्तम्यां वासरास्तिरवासरे सुवर्णक्षत्रे सुयोगे सुपकरणे विशेषविशिष्टायां प्रयुक्तौ श्रीमान् गोत्रस्य देवी पोचमदेवता सर्वेषां भक्तजनानां सम्पूर्णायुर्गता सिद्ध्यतं यजमानस्य गोत्रस्य नामधेयस्य पालकुलगोत्रस्य साई प्रथमरेड्डिनामधेयस्य शतभिषा-नक्षत्रप्रकारेण सम्पूर्णायुर्गता सिद्ध्यतं जन्मसमये श्रीदेवी पोचमदेवता सम्पूर्ण अनुग्रहता सिद्ध्यतं यजमानस्य पौष्मऋषिगोत्रस्य साईबाबानामधेयस्य जन्मसमये श्री देवी पोचमदेवता संपूर्ण अनुग्रहता सिद्धिद्वारा ऐश्वर्यप्राप्त्यर्थं देवी पोचमदेवता अनुग्रहता सिद्ध्यर्थं यजमानस्य गोत्रस्य नामधेयस्य चन्द्रमालगोत्रस्य वेणुगोपालनामधेयस्य उमादेवीनामधेयस्य हर्षवर्धननामधेयस्य हरिवर्धननामधेयस्य सहकुटुम्बानां यजमानस्य प्रबलगोत्रस्य दयानन्दनामधेयस्य वरलक्ष्मीनामधेयस्य नागराजनामधेयस्य वाणीसनन्दनामधेयस्य सहकुटुम्बानां यजमानस्य अच्युतगोत्रस्य विद्याकरनामधेयस्य भरणीनक्षत्रः सुनीतानामधेयस्य साहित्यनामधेयस्य अश्विनीनक्षत्रः सहकुटुम्बानां यजमानस्य अश्विनीलगोत्रस्य सत्यनारायणनामधेयस्य चन्द्रकलानामधेयस्य रविकुमारनामधेयस्य सुनीतानामधेयस्य सहर्षनामधेयस्य कृष्णनामधेयस्य सहकुटुम्बानां यजमानस्य गौतमसगोत्रस्य अनन्तरामनामधेयस्य इन्द्रादेवीनामधेयस्य साई आदित्यनामधेयस्य लक्ष्मीलेख्यानामधेयस्य सहकुटुम्बानां यजमानस्य चन्द्रकुलगोत्रस्य सन्तोषनामधेयस्य तथा सन्तोषकुमारनामधेयस्य गीतानामधेयस्य वेङ्कटम्मानामधेयस्य सहकुटुम्बानां यजमानस्य गोत्रस्य नामधेयस्य गौतमगोत्रस्य अभूतभुजमणिरामाचार्यनामधेयस्य सहकुटुम्बानां गोत्रस्य दुर्गापरिकुमारनामधेयस्य सहकुटुम्बानां कौण्डिन्यगोत्रस्य नरेन्द्रगोत्रस्य सहकुटुम्बानां यजमानस्य वेङ्कटरमणनामधेयस्य नामधेयस्य फाल्गुनीनामधेयस्य सहकुटुम्बानां रामानुजगोत्रस्य सन्दीपनामधेयस्य श्रवणीनामधेयस्य साईनामधेयस्य सहकुटुम्बानां वाग्दुरगोत्रस्य प्रभादेवनामधेयस्य चित्तानक्षत्रः दीपकनामधेयस्य चित्तानक्षत्रः ओं शैलजानामधेयस्य चित्तानक्षत्रः चित्तानक्षत्रः साहितीनामधेयस्य साहितीनामधेयस्य सुतीनामधेयस्य हस्तानक्षत्रः श्राव्यनामधेयस्य आश्लेषनक्षत्रः सहकुटुम्बानां कौंडिन्य ఎవరైనా మళ్ళీ గడియ పెట్టండి బయట గడియ పెట్టండి ఎవరు లోపల రానవారు सहकुटुम्बानां यजमानस्य कौण्डिन्यसगोत्रस्य वेणुगोपालनामधेयस्य कृत्तिकानक्षत्रः सरस्वतीनामधेयस्य मखानक्षत्रः हर्षानामधेयस्य उत्तराभाद्रानक्षत्रः दिविजानामधेयस्य मूलानक्षत्रः सहकुटुम्बानां भारद्वाजगोत्रस्य शशिधरवरप्रसादनामधेयस्य सरोजिनीनामधेयस्य सहकुटुम्बानां रामनगोत्रस्य मल्लय्यानामधेयस्य नागमणिनामधेयस्य
వంశీకృష్ణనామధేయస్య సహకుటుంబానాం మలకులగోత్రస్య వెంకటరమణారెడ్డినామధేయస్య శ్రీదేవినామధేయస్య సాయి మనస్వినామధేయస్య సాయి మనోజ్ఞానామధేయస్య సహకుటుంబానాం కశ్యపగోత్రస్య చంద్రకాంతనామధేయస్య నితిన్నామధేయస్య షర్మిలానామధేయస్య సహకుటుంబానాం నాగలగోత్రస్య అనిల్ కుమార్ నామధేయస్య సునీత నామధేయస్య సహకుటుంబానాం తిరుమలగోత్రస్య మహిపాలరెడ్డి నామధేయస్య మంజుల నామధేయస్య అశ్వరెడ్డి నామధేయస్య కవితా నామధేయస్య సహకుటుంబానాం కొరకలగోత్రస్య लक्ष्मण नामधेयस्య చంద్రకళ నామధేయస్య దివ్య నామధేయస్య నవ్య నామధేయస్య శ్రీకా నామధేయస్య బాబు నామధేయస్య మణికంఠ నామధేయస్య సహకుటుంబానాం బ్రహ్మదశగోత్రస్య అమరదీప్ నామధేయస్య కళ్యాణి నామధేయస్య అక్షతలక్ష్మి నామధేయస్య రిద్విక నామధేయస్య సహకుటుంబానాం నిర్మాణస్య మూరకులగోత్రస్య సుబ్రహ్మణ్యం నామధేయస్య రాజలక్ష్మి నామధేయస్య కృష్ణ నామధేయస్య రజనీ కుమార్ నామధేయస్య సాయి కుమార్ నామధేయస్య సాయి వైష్ణవి నామధేయస్య సహకుటుంబానాం యజమానస్య వశిష్ఠ మహారుషిగోత్రస్య కుమారస్వామి నామధేయస్య राजेश्वरी नामधेयस्य साई दिनेश नामधेयस्य श्रावणी नामधेयस्य श्रीहान नामधेयस्य साई राकेश नामधेयस्य सहकुटुम्बानां यजमानस्य नागस्य गोत्रस्य शान्तिस्वरूपपात्र नामधेयस्य प्रवाली नामधेयस्य अयान् नामधेयस्य सहकुटुम्बानां यजमानस्य आरोग्यगोत्रस्य चन्द्रमौली नामधेयस्य बुकलादेवी नामधेयस्य पृथ्वी नामधेयस्य सुषमा नामधेयस्य निर्वी नामधेयस्य सहकुटुम्बानां यजमानस्य भारद्वाजगोत्रस्य सुब्रह्मण्यं नामधेयस्य ज्येष्ठा नक्षत्र अपर्णा नामधेयस्य चित्ता नक्षत्र विश्वास नामधेयस्य उत्तराषाढ़ नक्षत्र अभिनव नामधेयस्य आरुद्र नक्षत्र सहकुटुम्बानां यजमानस्य आरुद्रगोत्रस्य राममोहन राव नामधेयस्य अमिता नामधेयस्य विपिन नामधेयस्य सहकुटुम्बानां कौंडिन्यगोत्रस्य मुखेश नामधेयस्य सोनी नामधेयस्य विकास नामधेयस्य अभिषेक नामधेयस्य सहकुटुम्बानां पशुपतिगोत्रस्य अशोककुमार नामधेयस्य शारदा नामधेयस्य हर्षिता हरीश नामधेयस्य विक्टोरिया नामधेयस्य दिया नामधेयस्य पप्पू नामधेयस्य सहकुटुम्बानां कौंडिन्यगोत्रस्य कनकराजु नामधेयस्य सीता नामधेयस्य ऋत्विक नामधेयस्य साई रक्षिता नामधेयस्य सहकुटुम्बानां यजमानस्य सनातनगोत्रस्य कृष्ण नामधेयस्य उमादेवी नाम सत्यप्रकाश नामधेयस्य चैतन्य नामधेयस्य दामेक्लगोत्रस्य वेंकटरमण नामधेयस्य लक्ष्मी नामधेयस्य सहकुटुम्बानां मुपवनस्य गोत्रस्य वंशीकृष्ण नामधेयस्य हिमजा नामधेयस्य सहकुटुम्बानां निर्वलगोत्रस्य रवींद्रनाथ रेड्डी नामधेयस्य सुभाष नामधेयस्य निहारिका रेड्डी नामधेयस्य कार्तिक रेड्डी नामधेयस्य सहकुटुम्बानां सुपर्णसगोत्रस्य चंद्रमूर्ति नामधेयस्य उत्तराषाढ़ नक्षत्र विशाली नामधेयस्य अश्विनी नक्षत्रः सहकुटुम्बानां यजमानस्य भारद्वाजगोत्रस्य विनोद कुमार नामधेयस्य शोभा नामधेयस्य करिश्मा नामधेयस्य कंचन नामधेयस्य सहकुटुम्बानां मृत्युंजयगोत्रस्य श्रीनिवास नामधेयस्य कविता नामधेयस्य सिद्धार्थ नामधेयस्य सहस्र नामधेयस्य सरोजिनी नामधेयस्य भाग्य नामधेयस्य सहकुटुम्बानां वेणुगोत्रस्य माधवी यज्ञेनि नामधेयस्य सहकुटुम्बानां शिवगोत्रस्य शंकरय्य नामधेयस्य पद्मावती नामधेयस्य गंगाधर नामधेयस्य माधवी नामधेयस्य साई श्रेया नामधेयस्य सहकुटुम्बानां कौंडिन्यगोत्रस्य रंगेगौर नामधेयस्य मंगम्मा नामधेयस्य साईराम नामधेयस्य तुलसी नामधेयस्य सहकुटुम्बानां कौंडिन्यगोत्रस्य अनिलगौर नामधेयस्य महेश्वरी नामधेयस्य दाश्विनी नामधेयस्य भाग्येश नामधेयस्य सहकुटुम्बानां पालकुलगोत्रस्य महेंद्र रेड्डी नामधेयस्य गीता नामधेयस्य ऋषिक रेड्डी नामधेयस्य सहकुटुम्बानां यजमानस्य नागुलगोत्रस्य भानुमूर्ति नामधेयस्य श्रवणा नक्षत्रः पुष्पवती नामधेयस्य हस्ता नक्षत्रः रविकुमार नामधेयस्य स्वाति नक्षत्रः सहकुटुम्बानां नागेश्वरगोत्रस्य मोहनराव नामधेयस्य अनुराधा नामधेयस्य कृतिका नक्षत्रः साई कृतिका नामधेयस्य हस्ता नक्षत्रः सहकुटुम्बानां महिपालगोत्रस्य विक्टोरिया महिपालगोत्रस्य वेंकटरामय्य नामधेयस्य ज्येष्ठा नक्षत्रः कल्याणी नामधेयस्य पुनर्वसु नक्षत्रः सहकुटुम्बानां नागेश्वरगोत्रस्य हर्षा नामधेयस्य कृतिका नक्षत्रः यज्ञश्री नामधेयस्य ज्येष्ठा नक्षत्रः माहिला नामधेयस्य हस्ता नक्षत्रः सहकुटुम्बानां यजमानस्य गोविंदगोत्रस्य पुरुषामृत नामधेयस्य संगीता नामधेयस्य संज्ञा नामधेयस्य श्रीना नामधेयस्य सहकुटुम्बानां उण्डालगोत्रस्य हरिकृष्णा नामधेयस्य सहकुटुम्बानां सम्पूर्णायुरारोग्यता सिद्ध्यर्थं यजमानस्य सहकुटुम्बानां क्षेमस्थैर्यविजयभयारोग्यैश्वर्याभिवृद्ध्यर्थम् इष्टकाम्यादि मनोरमं चावलसिद्ध्यर्थं महालक्ष्मी महाकाली महासरस्वती देवता सर्वदेव श्री देवी पोषण देवता सम्पूर्णता सिद्ध्यति मृत्युवती श्रावणमास प्रातःकाल संध्याकाल नित्य प्रातःकाल संध्याकाल कुसुमार्चनाख्यं करिष्ये अभिषेकार्चनं करिष्ये श्री आवायदेवताभ्यो नमः। ओम श्री आवायदेवताभ्यो नमः। श्रीमात्रे नमः। श्री महालक्ष्मी महाकाली महासरस्वती देवता सर्वदेव देवी पोषण देवताभ्यो नमः। ओम जयपरिणगं पादयो पादयो कुसुमार्चनं करिष्ये ध्यानं च घोरानं नयना माणिक्यमौलिकोचारानायकैकरात्मके शोभं पाणिग्रामं राजत्रामं महेन्द्र श्रीमात्रे नमः। श्रीमाता श्री महाराज्ञ श्रीमत्सिंहासने श्रीविजयमन सम्भूता देवता सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थ साधके शरण्ये त्र्यम्बके देवी नारायण नमोऽस्तु। श्रीमात्रे नमः। ध्यायामि ध्यायामि नवरत्नश्री सिंहासनादि लक्षितालोकं श्रीमात्रे नमः।
स्नानं मात्रो इष्टानुवस्थान अयोध्येर्वातनान अयनायकस्य योगसर्वमो दस्तस्य गादे देहनः सुतेरु मातरः तस्मा अरङ्गम् अमुवय सक्षयाज्ञया आपोजने धादिनः श्रीमात्रे नमः श्री देवी कोटिं देवताभ्यो नमः ॐ श्री आवाय देवताभ्यो नमः स्नानं वं जातवेदसे सनुवामसो ममराति यतो निदहाति वेदः सनः पुरुषदि दुर्गाणि विश्वान् आवेव सिन्धुं दुरिताप्यगणहेतामग्निवर्णान्तरसादुरन्तिं वै रोचनीं कल्पफलेषुष्टान् दुर्गान् देवीगुं शरणमहं प्रपद्ये परशिवसे नमः अग्ने त्वं वारयानभ्यो अस्मान् स्वस्ति भरति दुर्गाणि विश्वान् वत्सदुर्गे भोलानवरुदे भवातो कायुतमिमायतिवा विश्वानिनो दुर्गः जातवेदसिंहं मनाव दुर्गादिवर्षे अग्ने अग्निवन् मनसा गृणानो अस्माकं भोजविता तनूनां भवनादिनगं समानमुग्रमगनिगं विजयं परमासकस्ता आदोषनात्परवति दुर्गाणि विश्वाक्षामध्येव अधिदुरिताभ्यगणेः प्रथमाशकमेभ्यो धरेषुनास्य अवतानव्येषस्य पञ्चाग्ने तनुं प्रयस्वा पद्यन्त सौभागमाय विश्वा गोभिर्विष्टमय योनिषुक्तं तवेन्द्रविष्णागणि सञ्चलेम नागस्य विष्णु विशुम्बसानो वैष्णवेन्द्रोग आदरिन्दाङ्गाचार्यनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्भिः प्रचोदयात् ॐ शान्तिः रम्यवन्धामरणयन्तवन्दरसृजां निर्मामृण्मयीं लक्ष्मीं जातवेद ममावहादां मावः जातवेद लक्ष्मीमुपगामिनीं यस्यां निरञ्जं विद्याजं गामस्त्वं पुरुषानमसभोगामृतमध्यामस्विनाथप्रबोधनं देवे उपक्वये सेर्मा देवीभ्यतां कंसवर्णामरण्यप्राकारा मात्रान्दरन्दीनृत्तनदर्पयं देवं भासितां प्रवर्णां तामिहोपक्वये श्रीं चन्द्रां प्रभासां सागरं लोके देवी दृष्टावधारान्तां पद्मनेमीं शरणमहं प्रपद्ये लक्ष्मीर्मेण सद्भान्तामने आदित्यवर्णे तपसोदिजातो वनस्पतिसौ वृक्षोदविन्मः तस्य बलानि कृपानुदीपमाजान्तराजस्य भाज्या अलक्ष्मेः उपयोगिनां देवसकेतस्य विनाशः प्रातर्भोगराचेष्णं वेतनिधिं तथापुण्यसुधासामराज्येष्टां लक्ष्मीर्नाशनं भवन्तं च सर्वान् नीरमे गृहातो दुर्गद्भारान् लिखिष्टाङ्ग इवनेः ईश्वरेकं सर्वभूतानां तामिहोपयस्मिं श्रीकेर्मे भजतो अलक्ष्मीकेर्मे नश्यतो मनसत्यामा गोविन्दं राजसत्यमतीमहि वसुनागतमनस्यामीश्वरे वेदान्तसः कथमेन प्रजा भवतां वैष्णवगतमादिनं वासयमे कुले मातरं सुखमानं मातसनिधिं ध्याने वेदवसने गृहन्ति मातरं श्रीवासयमे कुले आर्धां पुष्करणे लक्ष्मीवर्णानियमान्यं सूर्यामृण्मये लक्ष्मीजातवेद ममावहाधां करणे विष्णुपिङ्गलामृतमालने चन्द्रामृण्मयीं लक्ष्मीं जातवेदं मावहादां मावः जातवेदो लक्ष्मीमभयामिं यस्यामृण्यं प्रभोतं जाबोधस्य स्वां विद्याजं पुरुषाणां विसजप्रयो भूत्वा विहियादादिमहं पञ्चविंशत्पञ्चाशीतामसरणविवेकानन्दकथमसैवामुखेदेशिरिशिवाः मणिगणगणे सागरा हेमकुं भैले नित्यं सर्वमहस्तां मुनिपरिगृहे यजमानसुसुभगृहे सर्वमानविद्यां लक्ष्मीं दासीभूत समस्तदेवभूतां लोकैकदीपां पुरां श्रीमन्दिरकटाक्षरब्रह्मेन्द्रगङ्गाधरां तां वैमभ्य कुटिम्बेन सर्वजां भद्रेण सुन्दर्यां सुखलक्ष्मीर्मोक्षलक्ष्मी देवलक्ष्मी सरस्वती श्रीलक्ष्मी वरलक्ष्मी सर्वसन्नां सर्वदा वराङ्गरूपासनमेवाङ्गैवाङ्गीकमलासनस्तां बालाकोटिप्रतिभावने साम्बदेहं योगीसरितां सर्वमङ्गलमां योगे शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवी नारायण नमोस्तुते महालक्ष्मी विष्णुमहे तन्नो लक्ष्मी प्रचोदयात् ॐ शान्तिः आवाय देवताभ्यो नमः श्रीमात्रे नमः महालक्ष्मी महाकाली महासरस्वती देवता स्वरूपे देवी भोजनदेवताभ्यो नमः शुद्धोदकस्नानं फलोदकस्नानं समर्पयामि क्षीरोदकस्नानं पुनः शुद्धोदकस्नानं पुनः शुद्धोदकस्नानं ॐ सहनाभवतु सहनौ भुनक्तु सर्वे ज्ञानवावहै ज्येष्ठज्ञातमहे नमस्तमारुभ्यमावहै
ओम शांति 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 अनावतो अनंतो ओम शांति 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 श्रीमात्रे नमः श्री देवी कोटिदेवताभ्यो नमः श्रीमात्रे नमः श्री देवी कोटिदेवताभ्यो नमः కొంచెం 5 నిమిషాలు నేను కాల్ చేస్తాను. పూజలో ఉన్నానండి. 5 నిమిషాల్లో కాల్ చేస్తాను. ఓం నమః శివాయ. ओम श्रीमात्रे नमः देवी पोचम देवताभ्यो नमः वस्त्रयुगं वस्त्राणि वसावता देहिवालसिद्धानन्दवसज्ञावादितमं तथान्विस्तत्यं मित्राभरण सचेदेशमङ्गलयज्ञं वधो यमागं समयतपस्यता सौभाग्यमस्मै तस्मायादास्तं विपरेतन श्रीमात्रे नमः देवी पोचम देवताभ्यो नमः वस्त्रयुगं समर्पयामि गन्धद्वारान्दुलाधनतां नित्यपुष्टाङ्गरिषे ईश्वरेयं सर्वभूतानन्तामिहोपये सलिन्दीयसे चन्दनं समर्पयामि हरिद्रागं कुम्भवदायकं गृहाण परमानन्द परमेश्वरि नमोऽस्तुते हरिद्रागमिति कुम्भवान् समर्पयामि इमासमेतश्रेष्ठा जगत्पादिपासिता पुत्रा सूर्यस्य रश्मदेः पुष्पं समर्पयामि चेमन्तिकावर्णचन्द्रकभाग्नादि पुन्नागराजि कलविरतामुष्टो मृगप्रमाणप्रसीदमल्लिका विद्वां पूजयामि जलसंगे श्रीदेवी कोचमदेवताभ्यो नमः श्रीमात्रे नमः देवी कोचमदेवताभ्यो नमः ओम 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 दुर्गाय नमः शिवाय नमः महालक्ष्मी नमः महागौर्यै नमः चन्द्रिकाय नमः सर्वज्ञाय नमः सर्वलोकेशाय नमः सर्वदेवबलप्रदाय नमः सर्वजगन्मयाय नमः पुण्याय नमः देवयोनिजाय नमः योनिजाय नमः भूमिजाय नमः निर्गुणाय नमः आधारशक्त्यै नमः निर्गुणाय नमः निरहङ्काराय नमः सर्वकर्मधन्याय नमः सर्वलोकप्रियाय नमः भाग्याय नमः सर्वदेवताय नमः पार्वत्यै नमः देवमात्रे नमः वनीसाय नमः विन्ध्यवासिने नमः देववत्ये नमः महामात्रे नमः कोटिसूर्यसमप्रभाय नमः देवताय नमः वन्यरूपाय नमः सतैर्जिताय नमः वन्यरूपिणे नमः प्रसयाय नमः प्रमज्याय नमः प्रसय वर्धिताय नमः कर्मज्ञानप्रदाय नमः कान्ताय नमः श्रीसंहारकाय नमः धर्मज्ञानाय नमः धर्मनिष्ठाय नमः सर्वकर्मनिष्ठाय नमः सर्वज्ञाय नमः सर्वज्ञाय नमः सर्वज्ञाय नमः धर्मसूर्याय नमः वर्धिताय नमः सूर्याय नमः देयाय नमः भूमिष्ठाय नमः ज्ञानमयाय नमः ज्ञानपूजिताय नमः सहस्राय नमः सहस्रमयाय नमः नित्याय नमः सुभाय नमः चिन्ताप्रवस्तकाय नमः भारत्याय नमः धर्मत्याय नमः नमः कराय नमः कुसुमनाय नमः ब्राह्मणाय नमः नारायणाय नमः रौद्राय नमः चन्द्राम्बरसूताय नमः ज्येष्ठाय नमः इन्द्राय नमः महामायाय नमः जगत्सरिताय नमः ब्रह्माण्डकोटिस्थानाय नमः कमनीय नमः कमलालयाय नमः कात्याय नमः कालातीताय नमः कालसंहारकाय नमः योगनिष्ठाय नमः योगगम्याय नमः योगितेयाय नमः तपस्विन्याय नमः ज्ञानरूपाय नमः निराकाराय नमः भक्तादिशोभदाय नमः भोगात्मयाय नमः भोगमात्रे नमः भोगेशाय नमः भोगधारणाय नमः सुधानादिमतिपदाय नमः शराधारादिवर्तिनाय नमः मोहिताय नमः शुभाय नमः शुभ्राय नमः सूक्ष्माय नमः मात्राय नमः निरासाय नमः निवाराय नमः निरसंकाराय नमः नित्यानन्दाय नमः राय नमः बलाय नमः सर्वज्ञानबलाय नमः अनन्ताय नमः सत्याय नमः सर्वरूपिणे नमः सरस्वत्याय नमः सर्वदाय नमः सर्वाभीष्ट प्रदाय नमः श्री आवाय देवताभ्यो नमः देवी कोचमदेवताभ्यो नमः ओम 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 प्रसूते नमः विभूते नमः विद्याय नमः प्रबोधाय नमः सत्याय नमः भगवत्याय नमः सर्वज्ञाय नमः परमात्माय नमः वाक्याय नमः ब्रह्माय नमः ब्रह्माय नमः सत्याय नमः स्वाहाय नमः शिवाय नमः हिरण्मय नमः लक्ष्मी नमः निशिष्टाय नमः भावयाय नमः आदित्याय नमः विद्याय नमः दीप्ताय नमः रुद्राय नमः वज्राय नमः कमलाय नमः कांताय नमः कामाक्षी नमः कुसुमाय नमः రెండు అగరవత్తులు తీసుకోండి అయ్యా కాంతాయ నమः అగరవత్తులు 2 తీసుకోండి కాంతాయ నమः కామాక్షి నమः కుసుమాయ నమः నిర్మలాయ నమः ఉదయాయ నమः హృదయాయ నమः హృదయాయ నమः అశోకాయ నమः అమృతాయ నమः దీప్తాయ నమः లోకాయ నమः ధర్మాయ నమः సత్యాయ నమः లోకమాత్రాయ నమः లోకమాత్రాయ నమः
विष्णुपक्षस्थलस्थान विष्णुमज्ञान वसुन्नाशन्म नारायण सुवासन दारिद्र्यम दैव्यम दुर्गुलादिम महाकालिम ब्रह्म विष्णु सुवात्म त्रिकालज्ञान संपन्नाय नमः भुवनेश्वर्याय नमः भगवान नारायण नमः माधवाय नमः गोविंदाय नमः विष्णुवे नमः संशोधनाय नमः त्रिविक्रमाय नमः ब्रह्मणाय नमः शेषाय नमः ऋषिकेशाय नमः विष्णुनाथाय नमः दामोदराय नमः शंकरनाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः अनिरुद्धाय नमः पुरुषोत्तमाय महादेवाय नमः मरुद्गुणाय नमः स्तवनाय नमः उपेन्द्राय नमः हरे नमः श्रीकृष्णाय नमः श्रीकृष्णाय परब्रह्मणे नमः महालक्ष्मी महाकाली महालक्ष्मी देवता सुगोरी देवी पूजार्चना कुंकुमार्चना समर्पयं ताम्बूलं दशतान्तरे मङ्गलनीराजनम् अनन्तरे मङ्गलनीराजनं वं वेदाहमे कुतनीराजनं वं वेदाहमेहं पुरुषं महात्मनादित्यवर्णं पुरुषद्वारे सत्यानि गोपानि नित्यधीरानामानि कृत्वा कुलनं विधास्ते एगर्य प्रजामय गोपायं विप्लाय जीवने समर्पयामि जय बोलो बोयनपल्ली पोचम्म माता की जय मंत्रपुष्पं वं जोपां पुष्पं वेदा पुष्पवान् प्रजावान् पुष्पवान् भवति चन्द्रमा वापां पुष्पं पुष्पवान् प्रजावान् पुष्पवान् भवति चन्द्रमा वा पुष्पं पुष्पवान् प्रजावान् पुष्पवान् भवति य एवं वेदा जोपां हायतनं वेद हायतनवान् भवति अग्निर्वा अपां हायतनं आयतनवान् भवति यो अग्नेर्हायतनं वेद आयतनवान् भवति या भोपाग्नेर्हायतनं आयतनवान् भवति य एवं वेदा जोपां हायतनं वेद हायतनवान् भवति वाजर्वा अपां हायतनम् आयतनवान् भवति यो भाजोरायतनं वेद आयतनवान् भवति या भोपै भाजोरायतनम् आयतनवान् भवति य एवं वेद योपाम् आयतनं वेद आयतनवान् भवति असौ वै तपन्नपाम् आयतनवान् भवति यो मुष्यतपदम् आयतनं वेद आयतनवान् भवति या भोवा मुष्यतपदम् आयतनम् आयतनवान् भवति य एवं वेद योपाम् आयतनं वेद आयतनवान् भवति चन्द्रमापाम् आयतनम् आयतनवान् भवति य चन्द्रमसम् आयतनं वेद आयतनवान् भवति या भोवै चन्द्रमसम् आयतनम् आयतनवान् भवति य एवं वेद योपाम् आयतनं वेद आयतनवान् भवति यो आयतनवान् भवति नक्षत्राणि वा अपाम् आयतनम् आयतनवान् भवति यो नक्षत्राणाम् आयतनं वेद आयतनवान् भवति या भोवै नक्षत्राणाम् आयतनम् आयतनवान् भवति य एवं वेदायोपाम् आयतनं वेद आयतनवान् भवति पर्जन्यो वा अपाम् आयतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति या भोवै पर्जन्यस्यायतनम् आयतनवान् भवति य एवं वेदायोपाम् आयतनं वेद आयतनवान् भवति संवत्सरो वा अपाम् आयतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति या भोवै संवत्सरस्यायतनम् आयतनवान् भवति य एवं वेदायो अप्सनावं प्रतिशतां वेद प्रत्येव दिशति किं तद्विष्णोर्बलमाहुः गादीप्ति किं परायणं एको यद्धारयद्धेवः रेजति रोदसी उभे भाताद्विष्णोर्बलमाहुः अक्षरादीप्तिरुष्यते पदार्थार्यद्धेवः विष्णोरेकमुत्तमं राजाधिराजा प्रसयदाहिने नमो भीं वै ईश्वरनाय कुर्महे समे कामान् कामकामाय मह्यं कामेश्वरो वै ईश्वरणो दधातु कुबेराय वै श्रवणाय महाराजाय नमः ओं तद्ब्रह्मा ओं तद्वायुः ओं तदात्मा ओं तत्सत्यं ओं तत्सर्वं ओं तत्पुरोर्नमः तत्सर्वभूतेषु गुहाय
वेस्तमोतशत्वं यज्ञस्त्वं षट्कारस्त्वं इन्द्रस्त्वं रुद्रस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः तदपापोज्योते रसोमतं ब्रह्मभोर्वस्त्रम् ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्माधिपति ब्रह्मा शिवो मे अस्तु सदा शिवों नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुप्रचोदयात् महालक्ष्मी च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् कात्यायनाय विद्महे कन्याकुमारी धीमहि तन्नो दुर्गे प्रचोदयात् सपरिवारः सुन्दरी आवाय देवता देवी पोचमदेवता वेदोक्तं दिव्य मंत्रवचनं नमस्कारं यानि पापानि जन्मानि कृतानि च तानि दर्शनं पदे पदे पापों कर्माणं पापात्मा पापसंपात रायमान् भवयादेव शरणागतसंनिधा सुनिधा सिद्धिः सर्वं तस्मात् कालस्य परमेश्वरी आत्मप्रदक्ष नमस्कारान् समर्प्यामि साष्टांग नमस्कारान् समर्प्यामि अपराध नमस्कारान् समर्पयामि मन्त्रहीनं क्रियाहीनं भक्तिहीनं परमेश्वरी यत्पूजितं मया देवी परिपूर्णं तथस्तु मया आवन षोडशोपदेशे पूजा भगवान भागवत सर्वात्म श्री देवी पोचम देवता सुप्रीत सुप्रसन्न भगवंत हेतुकमल समझे पोचम देवता पादुका अर्पितमस्तु प्रभावस्तु सहस्रकर्मा देवी जगमूला सदांतर सर्वगुण भारतमय भागम दूर्वादु स्वप्न नाशिनी श्रीमाते नमः देवी पोचम देवता नमः ओम वेदाहमेतन देवाजनम ओम वेदाहमेतं पुरुषं महन्तं विच्चवर्णं वसिष्ठवारे सर्वाणि रूपाणि विजत्य धीरः नामानि कृत्वा विधास्ते नय प्रजाम्य गोपाय निरपाय देवताय देवलो भोजनपल्ली पोचम्म माता की जय सगमानं भवति सदा युगपुरुष सदेन्द्रिय आयुष्येवेन्द्रिय प्रतिष्ठते रोचमान शोभन शुभमान कल्याणः पोचम देवता संपूर्ण अनुग्रहटासिद्धिद्वारा अष्टैश्वर्य प्राप्तस्तु अखंड महालक्ष्मी देवता अनुग्रह कटासिद्धिरस्तु तथास्तु देवी पोचम देवता अनुग्रह कटाक्ष सिद्धिरस्तु तथास्तु जय बोलो बोयनपल्ली पोचम्म माता की जय।